सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तुभ्यो नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे नस्तु सदा शिवो नमो हिरण्यमहावे हिरण्यवरुणाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये वसुपतये नमो नमः नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्नि रुद्राय नीलकण्ठाय सदाय मुक्तिसाधकं कलातरावदं सतं विनाशिलोकरक्षकं गणायकं विनाशिदेवदैत्यकं नदासुपासुनाथः नमामि तं विनायकं नरेदरादिभीकरं नभोदिताकपाश्वरं नमस्कुरारिगिर्जरं नदादिताकदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं गमाश्रये वराश्वरं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेधरोदरं वरं वरेवमत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यतत्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अय्यनादिमार्जनं चिरन्तनोक्तिभाजनं दुरारिपूर्वनन्दनं सुरारि सर्वसर्वणो प्रपञ्चासवीक्षणं धनञ्जयादिभूषणं कवचकान्तमन्दकान्तकात्मजम् अचिन्त्यरूपमन्त्रवीणमन्तराय वृन्दतं वृन्दरे निरन्तरं सतन्तमेव योगिनं तमेकतं चिन्तयामि छन्दतं महागणेश पञ्चरत्नमादरेण योगिनं प्रजल्पति प्रपादये हृदीश्वरं गणेश्वरं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यपादवे हिरण्यवरुणाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये वसुपतये नमो नमः ओम भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षयवीर्यचक्राः श्रियैरङ्गैस्तुष्ट्वाहुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शांति शांति शांतिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोधारम् अवधाधारम् अवधाधारम् अवाणोसानमवशिष्यम् अवपश्चाताद् अवपुरस्ताद् अव उत्तरादाद् अवदक्षिणादाद्